पीजी पाठशालायाम् अहं भवतां सर्वेषां स्वागतं व्याहरामि। मम नाम रमाकांत पाण्डेयः। वाराणस्याः अहं समागतोऽस्मि। मदीयं कार्यक्षेत्रं वाराणस्यां काशी हिंदू विश्वविद्यालयस्य व्याकरणविभागः। तस्मिन् विभागे सहायकाचार्यपदे नियुक्तः सन् अहं व्याकरणशास्त्रम् अध्यापयामि। विशेषतः अस्यां कक्षायां किमस्माभिः अध्येतव्यं, किंच चिन्तनीयम् इत्यस्मिन् विषये तत्र विचारम् अहं प्रस्तौमि। तत्र अस्फोटखण्डन कुर्वताम् आचार्याणां व्याकरणेन सह कथं भूतः सम्बन्धः इति विषये केचन विचाराः अस्माभिः उपस्थाप्यन्ते। सावधानेन सर्वैः श्रोतव्यम्। अत्र कियन्तः आचार्याः सन्ति जे व्याकरणस्य मूर्धन्यतमं सिद्धान्तं स्फोटभूतं न स्वीकुर्वन्ति। सर्वप्रथमं ते के सन्ति, तेषां नामानि अस्माभिः तावत् प्रस्तूयन्ते। तेषु सर्वप्रथमं तावत् नैयायिकाः सन्ति जे अस्फोट सिद्धांतं नैव स्वीकुर्वन्ति। नैयायिकाः कथयन्ति अस्फोटस्य आवश्यकता एव नास्ति। नैयायिकेषु जयन्तभट्टः एवं प्रतिजानीते, खण्डनं करोति जयन्तभट्टः। न्यायमञ्जर्यां जयन्तभट्टः कंठरवेण तावत् खण्डनं करोति, खण्डयति व्याकरणसिद्धान्तं। सः कथयति अस्फोटस्वीकरणे कश्चन लाभः न वर्तते, अपितु अस्फोटस्वीकरणे अत्यन्तं गौरवं वर्तते। सर्वाणि शास्त्राणि किमर्थं प्रकल्पन्ते प्रवर्तन्ते च, लाघवेन अस्माकीना प्रवृत्तिः स्यात्। लाघवेन वयं वर्तामहे, प्रवर्तामहे वयं, तदर्थमेव इमानि शास्त्राणि सन्ति। किन्तु व्याकरण शास्त्रं यत् लाघव प्रतिपादयितुं प्रतिजानीते तदेव शास्त्रम् अस्फोट सिद्धान्तं स्वीकरोति। गौरवपथि तावत् इदं शास्त्रं गच्छति इति ते प्रतिपादयन्ति। तत्र जयन्तभट्टः प्रतिजानीते कश्चन लाभः न विद्यते स्फोटस्वीकरणे, हानिः तावत् वर्तते। का? गौरवम्। यदि फलमुखं गौरवं कल्पनीयं चेत् तदा दोषाय न कल्पते, किन्तु इदं गौरवं निष्प्रयोजनं वर्तते, फलमुखं न वर्तते। अस्फोटस्वीकरणस्य किमपि प्रयोजनं नास्ति। निष्प्रयोजनत्वात् इदं गौरवम् अवश्यम् आदर्तव्यम्, आदरणीयं, स्वीकर्तव्यम् इदं गौरवम्। एतावता अस्फोटः नाङ्गीकर्तव्यः। विशेषरूपेण सः नैयायिकः जयन्तभट्टश्च कथयति यत् घटः इति शब्दः तस्य स्वरूपं सूत्रेण ग्राह्यः शब्दगुणकः, आकाशगुणकः। तर्हि सूत्रेण यः गृहीतः भवति, आकाश गुणकः यः भवति, आकाशे समवायेन वर्तमानः यः भवति, शब्दगुणकं तत्र आकाशलक्षणं करोति, किन्तु एवं नास्ति। सूत्रग्राह्यः शब्दगुणः स्वरूपः यः स एव शब्दः इति धिया तत्र सूत्रेण गृहीतः सन् 24 गुणेषु यः आगच्छति स एव शब्दः। किन्तु सूत्रेण गृहीतः कः भवति? नैयायिकः कथयति ध्वनिः। शब्दो द्विविधः तैः उच्यते, एकः व्यक्तः, अपरः अव्यक्तः। व्यक्तः रामः कृष्णः पटः इत्यादि व्यक्तः शब्दः।
अव्यक्तः शब्दः तावत् भेरी आघातः। तर्हि यथा अस्माभिः ध्वनेः द्वैभिद्यं स्वीक्रियते, प्राकृतध्वनिः वैकृतध्वनिः, तर्हि तस्यैव ध्वनेः तावत् शब्दत्वं तैः स्वीक्रियते। सः कथयति श्रोत्रग्राह्यः शब्दः स च शब्दः द्विविधः, भेरी आघातभूतः उच्चार्यमाणः सुस्पष्टः अर्थबोधकः प्राकृतः। एवं स्वीकरणेन सर्वोपि तावत् सिद्धान्तः लौकिकव्यवहारः सुरक्षितश्चेत् तदा किमर्थम् अयं स्फोटः स्वीकर्तव्यः? अयम् अस्फोटः विस्फोटात्मकः। तर्हि विस्फोटात्मकस्य स्फोटस्य स्वीकरणं तावत् सर्वथा समीचीनं नास्ति, गौरवात् त्यज्यते इति जयन्तभट्टस्य आशयः। तर्हि वैयाकरणाः कथयन्ति जयन्तभट्टाः प्रष्टव्याः यत् ध्वनीनाम् आसुविनाशित्वात्, समुदायस्य दुस्सकत्वात्, समुदायस्य संभवात् कः अर्थं प्रत्यायिष्यति, कः समुदायः अर्थं बोधयिष्यति इति जयन्तभट्टाः प्रष्टव्याः। यदि जयन्तभट्टः उत्तरयति यत् अस्तु सर्वेपि ध्वन्यात्मके शब्दे घटकतया प्रविष्टाः वर्णाः तृतीय क्षणे यदि प्रध्वंसिनः तर्हि तेषां समुदायः भवितुर्नार्हति, तर्हि अर्थः कः बोधयिष्यति इति शङ्का तु अवश्यमेव करणीया भवति। किन्तु शङ्का समीचीना नास्ति। नैयायिकः कथयति, जयन्तभट्टश्च कथयति यत् पूर्ववर्णस्य यत्क्रमेण उच्चारणं जातं, श्रवणं च जातं, ततः द्वितीयवर्णस्य तृतीयवर्णस्य एवं यादृशः यावान् क्रमः अस्ति, नष्टेपि तत्तद्वर्णानां तत्तद् क्रमविशिष्टः कश्चन संस्कारः अवशिष्टः। तेन संस्कारेण सहितः अन्तिमः वर्णः तावत् भवति। तर्हि संस्कारसहितः यः अन्तिमः वर्णः स एव वर्णः अर्थं बोधयिष्यति। तेन वर्णेन सर्वेषां वर्णानां साहाय्यं प्राप्य तेन वर्णेन अर्थबोधः जायते। अनया रीत्यैव तावत् स्तरनिर्वाहः भविष्यत्येव। तर्हि किमर्थम् अस्फोटसिद्धान्तः स्वीकर्तव्यः? संस्कारः यदि दृढीयान् भवति सः कथयति, यदि कदाचित् आक्षिप्येत संस्कारस्य व्यतिक्रमणं तावत् स्यात्, यदि संस्कारः व्यतिक्रमः स्यात्, विपरीतः संस्कारः स्यात्, तर्हि इष्टः अर्थः अन्तिमेन चरमेन वर्णेन कथं तावत् आगच्छेत्, कथम् इष्ट अर्थस्य प्रतीतिः स्यात्, विपरीतस्य अर्थस्य प्रतीतिः तावत् प्राप्ता भविष्यति। किन्तु जयन्तभट्टः स्पष्टं न्यायमञ्जर्यां कथयति, दृढीयान् यः संस्कारः, दृढीभूतः यः संस्कारः, सः संस्कारः कदाचिदपि विपरीतो न भवति। यदि संस्कारः अत्यन्तं सुदृढः, येन क्रमेण वर्णाः उच्चारिताः, अनुभूताः, तद् दृढ़ अनुभवबलात् दृढीयान् संस्कारः उत्पद्यते। दृढीयसा संस्कारेण युक्तः अन्तिमः यः वर्णः, सः वर्णः स्वकीयं प्रतिपिपादयिषितम् अर्थं, चिकीर्षितम् अर्थं बोधयिष्यत्येव। तदर्थं स्फोटसिद्धान्तः नाङ्गीकर्तव्यः इति सर्वप्रथमं नैयायिकाः वदन्ति, ये स्फोटं नैव स्वीकुर्वन्ति। एवमेव क्रमे अन्ये आचार्याः सन्ति मीमांसकाः। मीमांसकाः स्फोटम् अङ्गीकुर्वन्ति,
किंतु यादृशं स्फोटं वैयाकरणाः स्वीकुर्वन्ति तादृशं स्फोटं मीमांसकाः अपि न स्वीकुर्वन्ति। मीमांसकाः कथयन्ति स्फोटः अस्ति, किंतु यत् स्वरूपम् अस्माभिः स्फोटस्य प्रतिपादितं तत् स्वरूपं तैः नैव प्रतिपाद्यते। तेषां भिन्नता क्वास्ति कुमारिलभट्टेन बहुधा तावत् यद्यपि स्मृतिहेतुत्वं संस्कारस्य व्यवस्थितम् इत्यादि रीत्या सर्वं प्रतिपादितम् श्लोकवार्तिके कुमारिलभट्टेन, अर्थान्तरेषु सामर्थ्यं न तस्य प्रसिद्ध्यते इत्यादि बहुधा तावत् श्लोकवार्तिके कुमारिलभट्टेन प्रतिपादितम् अनादिनिधनं ब्रह्म इत्यादि भर्तृहरिणा प्रतिपादितम् अस्माकं सिद्धान्तः, किंतु एतत् सर्वं यत् कुमारिलभट्टेन श्लोकवार्तिके प्रतिपादितं तत् सर्वथा अस्मद्भिन्नं वर्तते। तैरुच्यते वर्णस्फोटः यादृशः वैयाकरणैः स्वीक्रियते तादृशः मीमांसकः कथयति अस्माभिः न स्वीक्रियते। तैः स्वीक्रियते वर्णस्फोटपदेन प्रकृतिस्फोटः प्रत्ययस्फोटः, मीमांसकः कथयति प्रकृतिस्फोटः प्रत्ययस्फोटः वर्णस्फोटपदेन ग्रहणं न भवति। तैरुच्यते यः स्वतंत्र वर्णः वर्तते समुदाय घटकीभूतः वर्णः, सः वर्णः अर्थं बोधयति। एवं स्वतंत्रः खलु कश्चित् वर्णः सोपि अर्थं बोधयति इति रीत्या भिन्नमेव वर्णस्फोटं सः अंगीकरोति मीमांसकः। अस्फोटस्य बृहच्चर्चा तावत् श्लोकवार्तिके कुमारिलभट्टेन कृता, किंतु व्याकरण सिद्धांत भिन्नैव चर्चा तैः संपादिता। तस्मादस्माभिः एतेषां मीमांसकानां परिगणनं वैयाकरण सिद्धान्ते तावन्न क्रियते। एतेषामपि परिगणनं खण्डनवादिनाम् आचार्याणां मध्ये अस्माभिः क्रियते। एतेपि स्फोट खण्डनवादिनः सन्ति, अस्फोट विस्फोटकाः सन्ति। एवं वेदान्तिनः अपि स्फोटं नैव अङ्गीकुर्वन्ति। यद्यपि शाङ्करभाष्ये भगवत्पाद शङ्कराचार्यः अस्फोटं चर्चितवान्, कुत्र कुत्र यत्र कुत्रापि चर्चां कृतवान् भगवत्पादः, किन्तु अस्फोटं नैव तावत् भगवत्पादः अङ्गीकरोति। तर्हि वेदान्तिनः कथयति अस्माकं मते विभुः नित्यः अस्फोटः अस्तेव नहि, विभुः केवल परमात्मा ब्रह्म स एव सच्चित् आनंद स्वरूप परमात्मा विभुर्विद्यते। अन्यः कश्चन अनादिः विदुः निरवयवः अखण्डः कश्चन पदार्थः एव नास्ति। तर्हि अस्फोटवादम् उपस्थाप्य अस्फोटवादम् अनूद्य शङ्कराचार्येण भगवत्पादेन अस्फोटवादस्य प्रखण्डनं तावत् शाङ्करभाष्ये कृतं। तस्मात् वेदान्तिनामपि वर्गीकरणम् अस्फोट खण्डन कुर्वताम् आचार्याणां मध्ये तत्र अस्माभिः क्रियते। यच्च अस्माभिः विचार्यते यत्र अस्फोट खण्डन कुर्वताम् आचार्याणां समीक्षा अत्र क्रियते। पुनः विशिष्टाद्वैत वेदान्तिनः द्वैत वेदान्तिनः, तर्हि विशिष्टाद्वैतवादी अपि स्फोटं नाङ्गीकरोति। विशिष्टाद्वैतवादी स्वकीयेषु बहुषु ग्रन्थेषु तत्र स्फोटवादम् उपस्थाप्य खण्डनं तत्र चक्रुः विशिष्टाद्वैत वेदान्तिनः। तथैव द्वैत वेदान्तिनः अपि अस्फोटवादं सर्वथा उपस्थाप्य पूर्वपक्षतया अनूद्य अस्फोटवादनं तत्र प्रत्याचख्यौ द्वैत वेदान्ति। एवं रीत्या तत्र पंच आचार्याः सन्ति ये स्फोटं नैव अङ्गीकुर्वन्ति। ते सन्ति नैयायिकाः एकः, मीमांसकाः वेदान्तिनः, विशिष्टाद्वैत वेदान्तिनः, द्वैत वेदान्तिनः इति रीत्या एते पंच आचार्याः सन्ति ये अस्फोटं खण्डयन्ति नाङ्गीकुर्वन्ति। तेषां वर्गीकरणम् अस्माभिः यत्र कृतं, किन्तु विशेषरूपेण अस्मिन् क्रमे पाठशालायामत्र व्याकरणस्य विचारबिन्दौ
द्वितीयः अपि सिद्धान्तः अस्माभिः संक्षेपेण तत्र विचारणीयः। बहु प्रसिद्धः अयं सिद्धान्तः वर्तते इति। स सिद्धान्तः प्रतिभावाक्यार्थः। तर्हि व्याकरणसम्प्रदाये प्रतिभावाक्यार्थः इति पक्षम् अत्यन्तं पोषयति वैयाकरणः। तर्हि प्रतिभावाक्यार्थः कः? बहु प्रसिद्धः अयं सिद्धान्तः। भवन्तः जानन्तु प्रतिभापदेन कस्य ग्रहणं भवति। तर्हि सर्वप्रथमम् एतस्य सिद्धान्तस्य व्यवस्थापनं केवलं भर्तृहरिः एव करोति। न कुत्रचिदपि कौण्डभट्टेन प्रतिभायाः स्वरूपं वाक्यार्थबोधप्रसङ्गे वर्णितं, न वा नागेशभट्टेन मञ्जूषायां वैशद्येन तावत् प्रतिभायाः स्वरूपं समुपवर्णितं। किन्तु भर्तृहरिः प्रथमः आचार्यः यत् प्रतिभावाक्यार्थम् उपस्थापयति तस्य विचारः अत्र अस्माभिः कर्तव्यः। यतोहि विशिष्टः अयं सिद्धान्तः, शब्द संबंधी अयं सिद्धान्तः, शब्दम् आश्रित्य वाक्यार्थबोधो जायते इति रीत्या तत्र प्रतिभावाक्यार्थः अस्माभिः विचार्यते। तर्हि प्रतिभायाः स्वरूपविषये भर्तृहरिः तावत् प्रतिपादयति, विच्छेदग्रहणे अन्येषां प्रतिभान्यैव जायते वाक्यार्थः इति तामाहुः पदार्थैः उपपादिताम्। एवं रीत्या प्रतिभायाः स्वरूपं तावत् भर्तृहरिणा उपस्थापितं। विच्छेदग्रहणे अन्येषां, तर्हि अन्येषां पदार्थानां ग्रहणं विच्छेदतया भवति। यदि एकं वाक्यम् अखण्डं वा सखण्डं वा अस्माभिः वाक्यं तावत् अङ्गीक्रियते, तदा तत्र वाक्ये घटकतया प्रविष्टानि यावन्ति पदानि सन्ति तेभ्यः पदेभ्यः जायमानाः यावन्तोपि अर्थाः सन्ति ते सर्वेपि अर्थाः विच्छिन्नाः पृथक् भूय वर्तन्ते, परस्परं संश्लिष्टाः उपश्लिष्टाः अर्थाः न सन्ति। तर्हि सर्वे पदार्थाः परस्परम् आकाङ्क्षां धृत्वापि आकाङ्क्षायुक्ताः सन्तः अपि सर्वे पदार्थाः विच्छेदतया पृथक् भूय तावद् वर्तन्ते। यदि पृथक् भूय वर्तन्ते तर्हि संश्लेषः कथं भविष्यति? यः संश्लेषः सः संश्लेषः प्रतिभैव जायते, प्रतिभया तावत् संश्लेषः जायते। तया प्रतिभया यः संश्लेषः भवति सः संश्लेषः तादर्थ्यात् ताक् शब्दमिति रीत्या प्रतिभा रूपः संश्लेषः। तत्र कार्यकारणयोर्मध्ये भेदः न वर्तते। तत्र या प्रतिभा वर्तते शब्देन उद्बुद्धा, शब्देन वाक्यघटक शब्दं श्रुत्वा अस्माकीना प्रतिभा तावद् उद्बुद्धा भवति। सा प्रतिभैव तावत् इदानीं तां प्रतिभां वाक्यार्थम् आहुः, तां प्रतिभां वाक्यार्थं तत्र आहुः अन्ये वैयाकरणाः। एवं रीत्या प्रतिभायाः वाक्यार्थत्वं तैः तावत् निरूपितं। किन्तु या प्रतिभा स एव वाक्यार्थः इति धिया विच्छेदग्रहणे अन्येषां प्रतिभान्यैव जायते इति रीत्या वाक्यार्थस्तामाहुः पदार्थैरुपपादिताम् इति धिया यत् प्रतिभायाः वाक्यार्थत्वं निरूपितम् आदौ भर्तृहरिणा, तस्याः प्रतिभायाः स्वरूपं किमस्ति? तो तस्याः प्रतिभायाः स्वरूपं तैरुक्तं यत् अनिर्वाच्या प्रतिभा वक्तुमशक्या। कथम् इदं तत् इति वक्तुमशक्या तैः वाक्यपदीयग्रन्थे प्रतिपादितं। यदि इदं तत् एवं रूपेण तत्र प्रतिभायाः वर्णनं कर्तुं न शक्यते। यथा घटं धृत्वा अस्माभिः वक्तुं शक्यते अयं घटः, पटं तावत् संगृह्य इदं वक्तुं शक्यते अयं पटः। किन्तु प्रतिभा एतादृशी न विद्यते, जां प्रतिभाम् आश्रित्य इदं वक्तुम् अस्माभिः शक्येत यत् इयं प्रतिभा इदं तदिति। एवं रीत्या इदं तदिति वक्तुम् अशक्यत्वात् प्रतिभा तावत् का वर्तते? तदा व्याख्याकृतभिरुच्यते प्रतिभा जन्मान्तरीय संस्कार विशेषः, संस्कार सहित भावना, संस्कार युक्ता भावना, संस्कार विशेषभूता भावना वा प्रतिभा इति उच्यते। तो प्रतिभा जन्मान्तरीय संस्कार विशेषात्मिका प्रतिभा विद्यते।
तामेव प्रतिभां कालिदासः अभिज्ञान शाकुन्तले तावद् वर्णयति सताभि संदेह पदेषु वस्तुषु प्रमाणमन्तः कर्ण प्रवृत्तयः। तर्हि अंतःकरण प्रवृत्तयः, अंतःकरणे यः संस्कारः, प्रवृत्तिः नाम संस्कारः, तर्हि अंतःकरणे याः याः प्रवृत्तयः तावत् प्रवर्तन्ते तया तया प्रवृत्त्या तत्र संदेहस्य निवृत्तिः भवति। सतामि संदेह पदेषु वस्तुषु प्रमाणमन्तः कर्ण प्रवृत्त्यः इति धिया कालिदासः अपि व्याकरण सिद्धान्तं तावत् निरूपयति यत् सज्जनानां यस्मिन् कस्मिन्नपि वस्तुनि यदि संदेहः उपजायते तर्हि तस्य सत्पुरुषस्य अंतःकरणस्य याः याः प्रवृत्तयः सन्ति ताः ताः प्रवृत्तयः तं तं वस्तु तत्त्वं प्रमाणयति, प्रमाज्ञानं कारयति। एवं रीत्या तर्हि अंतःकरणे प्रवृत्तिपदेन कस्य ग्रहणं भवति? अंतःकरणवृत्ति प्रवृत्ति शब्देन तावत् प्रतिभायाः ग्रहणं भवति। प्रतिभया जन्मान्तरीय संस्कार विशेषेण तावदिदं ज्ञातुं शक्यं यत् इदं प्रमात्मकम् इदं भ्रमात्मकम् इत्येतत् सर्वं तावत् ज्ञातुं शक्यं प्रतिभयैव। इति रीत्या प्रतिभायाः तावद् वर्णनम् अस्ति। विशेषरूपेण इदं तावद् ध्येयं यत् प्रतिभायाः कियन्तः भेदाः सन्ति। तर्हि प्रतिभायाः भर्तृहरिणा षड्भेदाः प्रतिपादिताः। तत्र कारणभेदात् प्रतिभायाः वैविध्यं वर्तते इति। षड्भेदाः के सन्ति? तत्र प्रथमा तावत् प्रतिभा वर्तते स्वभावजन्या प्रतिभा। तर्हि स्वभावजन्या प्रतिभा एका प्रतिभा भवति स्वभावतः तावत् प्राप्ता भवति, स्वभाववशात् प्राप्ता भवति। यथा वानराः सन्ति, ते शाखायाः शाखान्तरं तावत् प्लवन्ति, एकां शाखां प्राप्य शाखान्तरं तावत् गच्छन्ति। वानराः पशवः किमर्थं गच्छन्ति, किमर्थं कुर्वन्ति? तेषां स्वभावः तत्स्वभावेन प्लवंगरूपं यत् शाखान्तरगमनरूपं यत् तत्त्वं वर्तते तत्तत्त्वं प्रतिभया तावत् आगतं भवति। स्वभावजन्या सा प्रतिभा वर्तते यया प्रतिभया ते प्लवन्ति इतस्ततः गच्छन्ति। अतः सा प्रतिभा पशु पक्षिषु तावत् दृश्यते, स्वभावजन्या प्रतिभा। एवं द्वितीया प्रतिभा तावत् विद्यते सदाचारजन्या। सदाचारजन्या एका प्रतिभा भवति। सदाचारः द्विविधा भवति। भर्तृहरिः वदति सदाचारो द्विविधः। एकः सदाचारः शास्त्रविहित तपश्चरणं सदाचारः। शास्त्रेण यद्विहितं तदनुसारं जीवनयापनं वयं कुर्मः तत्तपश्चरणं सदाचारः। शास्त्रेण यन्निषिद्धं तन्निषिद्धाचरणम् अस्माभिः न क्रियते। शास्त्रेण यद् विहितं तद् विहितम् अनुष्ठानम् अस्माभिः अनुष्ठीयते। एवं भूतं यत् तपश्चरणं सः एकः सदाचारः। एवं द्वितीयः सदाचारः स्वाध्यायः। स्वाध्याये प्रमादः न कर्तव्यः, मा प्रवदितव्यः। वेदवाक्यमपि वर्तते प्रमादः नैव विधेयः स्वाध्याये। यदि स्वाध्यायः अस्माभिः क्रियते तत् स्वाध्यायः अपि अस्माकं तपः। तर्हि स्वाध्यायभूतं यत् तपः सोपि सदाचारः, शास्त्रविहित अनुष्ठानरूपं यत् तपश्चरणं सोपि सदाचारः। एवं रीत्या सदाचारजन्या द्वितीया प्रतिभा भवति। तर्हि सदाचारजन्या प्रतिभा द्वितीया। इयं प्रतिभा यथा ऋषयः सन्ति। ऋषयः अस्मान् दृष्ट्वा अस्माकीनं यत् भविष्यं भूतकालिकं वर्तमानकालिकं यत् अस्माकीनं ज्ञानं तत्सर्वं जानन्ति, ज्ञातुं सक्षमा भवन्ति, ज्ञातुं शक्नुवन्ति। तत्र किं कारणं? तेषां प्रतिभा वर्तते अत्यन्तं तावत् गूढतमा प्रतिभा तेषु ऋषिषु वर्तते। तर्हि
ऋषीणाम सा प्रतिभा या प्रतिभा आगता कथम आगता सदाचारेण आगता यतो हि ते सदाचारिणा भवन्ति अतः सदाचार माध्यमेन सा प्रतिभा आगता सा प्रतिभा सदाचारजन्या एवं रीत्या भूत भविष्य वर्तमान कालिकं सर्वम् अपि ज्ञानं तैः कर्तुं शक्यन्ते प्रतिभावशात् एवमेव भर्तृहरिः तावत् वदति तृतीया प्रतिभा तावत् अभ्यासजन्या भवति तृतीया प्रतिभा अभ्यासेन तावत् आगच्छति यदि शास्त्राणाम् अभ्यासः अस्माभिः क्रियते कक्षायां कक्षा प्रचलति भवन्तः तिष्ठन्ति अधीयन्ते किन्तु अभ्यासः न क्रियते गुरुः जं पाठं पाठयति भवान् शृणोति किन्तु प्रकोष्ठे गत्वा तत्र गत्वा व्यासंगवशात् नैव अभ्यसते अभ्यासं न करोति भवान् तदा प्रतिभा तावत् नैव आगच्छति तस्मात् अभ्यासेनापि प्रतिभा उत्पन्ना भवति सा प्रतिभा अभ्यासजन्या प्रतिभा तावत् तृतीया प्रतिभा अभ्यासजन्या यथा उदाहरणम् अस्माभिः दीयते यथा कश्चन कूपखानकः विद्यते सः कूपं खनति किन्तु कूपखननात् पूर्वं स एव जानाति कूपखानकः कुत्र जलं प्राप्तं भविष्यति कस्मिन् स्थाने कस्यां भूमौ जलं तावत् सद्यः प्राप्तं भविष्यति इति कश्चनपि दैवज्ञः नैव जानाति कश्चन अन्यः नैव जानाति केवलं कूपखानकः वर्तते सः भूमिं दृष्ट्वा मृत्कलं गृहीत्वा जानाति तज्ज्ञानं कथमागतं जलम अस्यां भूमौ वर्तते अत्यन्तं सन्निकटे वर्तते इत्यत् सर्वं ज्ञानं कूपखानकेन कथं कृतम् अभ्यासात् कृतं तैः अभ्यासः कृतः तेन अभ्यासेन प्रतिभा तावदुत्पन्ना तया प्रतिभया तत्र भूमौ जलस्य ज्ञानं तस्य भवति इति अभ्यासजन्या प्रतिभा भवति एवमेव चतुर्थी तावत् प्रतिभा योगजन्या अस्माभिः योगः क्रियते योगः यदि क्रियते तर्हि योगबलात् योगी भवति सर्वं जानाति तर्हि योगबलात् प्रतिभा तावत् उत्पद्यते तया प्रतिभया सर्वं ज्ञातुं शक्नोति सः योगी इति रीत्या योगजन्यापि प्रतिभा भवति एवमेव पंचमी प्रतिभा तावत् अदृष्टजन्या भवति अदृष्टजन्या प्रतिभा भवति यतोहि न किमपि करोति न अभ्यासं करोति न सदाचरणं करोति न योगं करोति तथापि कस्यचित् पुरुषस्य पार्श्वे प्रतिभा वर्तते सुंदरं गायति यथा कोकिलः वसंत ऋतौ सुंदरं रमं करोति कथं करोति न हि रव शिक्षणार्थं सुंदर उच्चारण शिक्षणार्थं कुत्र गच्छति कोकिलः तथापि सुंदरं शब्दं करोति तत्र कारणं किमस्ति अदृष्टवशात् प्रतिभा तेन प्राप्ता अतः अदृष्टजन्यापि प्रतिभा भवति कश्चन बालः सुंदरं गायति न तावत् सांगीतिकं किमपि पठति न अभ्यासं करोति तथापि सुंदरं सर्वं करोति कथं करोति अदृष्टवशात् करोति अदृष्टवशात् तस्य प्रतिभा वर्तते अदृष्टजन्या प्रतिभा वर्तते तया प्रतिभया तावत् सर्वं सुंदरं कर्तुं तावत् शक्नोति सः इति रीत्या तत्र अदृष्टजन्यापि प्रतिभा भवति षष्ठी प्रतिभा वर्तते सिद्धिजन्या प्रतिभा सिद्धि अस्माभिः प्राप्यते यदा कश्चन तादृशः प्रभावः अनुष्ठीयते तादृशं कार्यं तादृशम् अनुष्ठानम् अस्माभिः क्रियते किमपि देवा आराधनम् अस्माभिः अनुष्ठीयते तेन अनुष्ठानेन तावत्
सिद्धि ही तावत् समागता तत्सिद्धिजन्या तावत् प्रतिभा आगच्छति तया प्रतिभयापि किमपि ज्ञातुं शक्यते। एवं रीत्या भर्तृहरिः प्रतिभायाः षड्भेदाः समुपवर्णिताः। प्रतिभायाः वाक्यार्थत्वं कथम् अस्ति एतत् सर्वं तैः निरूपितं। किंच प्रतिभायाः कार्यहेतुत्वं कथं वर्तते इत्यस्मिन् विषयेपि भर्तृहरिणा बहु प्रतिपादितम्। अत्र एतस्मिन् विषये चिन्तनम् अस्माभिः कृतं किमर्थं यत् अस्माकं चिन्तनस्य विषयः स्फोटः आसीत्, किन्तु अस्फोटः शब्दः, शब्देन तावत् इयं प्रतिभा उद्बुद्धा भवति, पदार्थेन तावत् इयं प्रतिभा उद्बुद्धा भवति। तस्मात् शब्द संबंधिनी यतः इयं प्रतिभा आसीत् तस्मादेव कारणात् शीर्षकत्वेन प्रतिभावाक्यार्थः इति एकः बिन्दुः अस्माभिः अङ्गीकृतः। जं बिन्दुमाश्रित्य तत्र विचाराः प्रस्तुताः। मन्येऽहं नूतनं सिद्धान्तं विज्ञाय भवन्तः अत्यन्तं प्रसन्नाः भविष्यन्ति इति अस्माकं दृढीयान् विश्वासः इत्युक्त्वा सर्वेभ्यः उपस्थितेभ्यः पाठशालायां छात्रेभ्यः धन्यवादान् प्रदाय विरमामि। धन्यवादाः। नमस्काराः।